हरिः ओम जदनेन जन्मय जन्तो देवास्तानि धर्माणि प्रथमान्या षण्णाः देहनागं महिमानः सचन्द्र यत्र पूर्वे साध्याः शन्ति देवाः नमो व्रातपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशने सुताय श्रीवरदमूर्तये नमः सेवन्तिकापकुलचुम्बकपाटलाब्जये पुण्णागजातिकरवीररसाल पुष्पये बिलवप्रबाल तुलसीधनमन्दिरेभिः त्वं पूजयामि जगदेश्वर मे प्रसीद नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिरमया दत्तो ग्रहाणां परमेश्वर शांगाय परिवाराय सायुधाय सशक्तिकाय श्रीमद्भागवत महापुराणाय नमः मंत्रपुष्पाञ्जलिं समर्पयामि।